श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 59तमः सर्गः। तस्मिन् हते राक्षससैन्यपाले प्लवङ्गमानां वृषभेण युद्धे भीमायुधं सागरतुल्यवेगं विदुद्रुवे राक्षसराजसैन्यम्। गत्वाथ रक्षोऽधिपतेः शशंसुः सेनापतिं पावकसूनुशस्तं तच्चापि तेषां वचनं निशम्य रक्षोऽधिपः क्रोधवशं जगाम। संख्ये प्रहस्तं निहतं निशम्य शोकार्दितः क्रोधपरीतचेताः उवाच तान्नैरृतयोधमुख्यान् इन्द्रो यथा चामरयोधमुख्यान्। नावग्नारिपवे कार्या यैरिन्द्रबलसूदनः सूदितः सैन्यपालो मे सानुयात्रः सकुञ्जरः। सोऽहं रिपुविनाशाय विजयाय विचारयन् स्वयमेव गमिष्यामि रणशीर्षं तदद्भुतम्। अद्य तद्वानरानीकं रामं च सह लक्ष्मणं निर्दहिष्यामि बाणौघैः वनं दीप्तैरिवाग्निभिः। अद्य सन्तर्पयिष्यामि पृथिवीं कपिशोणितैः। स एव मुक्त्वा ज्वलनप्रकाशं रथं तुरङ्गोत्तमराजयुक्तं प्रकाशमानं वपुषा ज्वलन्तं समारुरोहामरराजशत्रुः। सशङ्खभेरीपणवप्रणादैः आस्फोटितक्ष्वेलितसिंहनादैः पुण्यैः स्तवैश्चाप्यभिपूज्यमानः तदा ययौ राक्षसराजमुख्यः। सशैलजीमूतनिकाशरूपैः मांसादनैः पावकदीप्तनेत्रैः बभौ वृतो राक्षसराजमुख्यः भूतैर्वृतो रुद्र इवासुरेश्वरः। ततो नगर्याः सहसा महौजाः निष्क्रम्य तद्वानरसैन्यमुग्रं महार्णवाभ्रस्तनितं ददर्श समुद्यतं पादपशैलहस्तम्। तद्राक्षसानीकमतिप्रचण्डम् आलोक्य रामो भुजगेन्द्रबाहुः विभीषणं शस्त्रभृतां वरिष्ठम् उवाच सेनानुगतः पृथुश्रीः। नानापताकाध्वजशस्त्रजुष्टम् प्रासाशिशूलायुधशस्त्रजुष्टम् सैन्यं गजेन्द्रोपमनागजुष्टम् कस्येदमक्षोभ्यमभीरुजुष्टम्। ततस्तु रामस्य निशम्य वाक्यम् विभीषणः शक्रसमानवीर्यः
शशंस रामस्य बलप्रवेकं महात्मनां राक्षसपुङ्गवानाम्। योऽसौ गजस्कन्धगतो महात्मा नवोदितार्कोपमताम्रवक्त्रः प्रकम्पयन्नागशिरोऽभ्युपैति ह्यकम्पनं त्वेनमवेहि राजन्। योऽसौ रथस्थो मृगराजकेतुः धून्वन्धनुः शक्रधनुप्रकाशम् करीव भात्युग्रविवृत्तदंष्ट्रः स इन्द्रजिन्नाम वरप्रधानः। यश्चैष विन्ध्यास्तमहेन्द्रकल्पः धन्वीरधस्तोतिरधोतिवीरः विस्फारयन् चापमतुल्यमानम् नाम्नातिकायोऽतिविवृद्धकायः। योऽसौ नवार्कोदितताम्रचक्षुः आरुह्य घण्टानिनदप्रणादम् गजं खरं गर्जति वै महात्मा महोदरो नाम स एष वीरः। योऽसौ हयं काञ्चनचित्रभाण्डम् आरुह्य सन्ध्याभ्रगिरिप्रकाशम् प्रासं समुद्यम्य मरीचिनद्धम् पिशाच एषो शनितुल्यवेगः। यश्चैष शूलं निशितं प्रगृह्य विद्युत्प्रभं किङ्करवज्रवेगं वृषेन्द्रमास्थाय गिरिप्रकाशम् आयाति योऽसौ त्रिशिरा यशस्वी। असौ च जीमूतनिकाशरूपः कुम्भः पृथुव्यूढसुजातवक्षाः समाहितः पन्नगराजकेतुः विस्फारयन् भाति धनुर्विधून्वन्। यश्चैष जाम्बूनदवज्रजुष्टम् दीप्तं सधूमं परिघं प्रगृह्य आयाति रक्षो बलकेतुभूतः त्वसौ निकुम्भोद्भुतघोरकर्मा। यश्चैष चापाशिशरौघजुष्टं पताकिनं पावकदीप्तरूपं रथं समास्थाय विभात्युदग्रः नरान्तकोऽसौ नगशृङ्गयोधी। यश्चैष नानाविधघोररूपैः व्याघ्रोष्ट्रनागेन्द्रमृगाश्ववक्त्रैः भूतैर्वृतो भाति विवृत्तनेत्रैः सोऽसौ सुराणामपि दर्पहन्ता। यत्रैतदिन्दुप्रतिमं विभाति छत्रं सितं सूक्ष्मशलाकमग्र्यम् अत्रैष रक्षोऽधिपतिर्महात्मा भूतैर्वृतो रुद्र इवावभाति। असौ किरीटी चलकुण्डलास्यः नगेन्द्रविन्ध्योपमभीमकायः महेन्द्रवैवस्वतदर्पहन्ता रक्षोऽधिपः सूर्य इवावभाति। प्रत्युवाच ततो रामः विभीषणमरिन्दमम् अहो दीप्तो महातेजाः रावणो राक्षसेश्वरः आदित्य इव दुष्प्रेक्ष्यः
रश्मिभिर्भाति रावणः सुव्यक्तं लक्षये ह्यस्य रूपं तेजः समावृतम् देवदानववीराणां वपुर्नैवं विधं भवेत् यादृशं राक्षसेन्द्रस्य वपुरेतत्प्रकाशते सर्वे पर्वतसङ्काशाः सर्वे पर्वतयोधिनः सर्वे दीप्तायुधधराः योधाश्चास्य महौजसः भाति राक्षसराजोऽसौ प्रदीप्तैर्भीमविक्रमैः भूतैः परिवृतस्तीक्ष्णैः देहवद्भिरिवान्तकः दिष्ट्यायमद्य पापात्मा मम दृष्टिपथं गतः अद्य क्रोधं विमोक्ष्यामि सीताहरणसम्भवम् एवमुक्त्वा ततो रामः धनुरादाय वीर्यवान् लक्ष्मणानुचरस्तस्थौ समुद्धृत्य शरोत्तमम् ततः स रक्षोऽधिपतिर्महात्मा रक्षांसि तान्याह महाबलानि द्वारेषु चर्यागृहगोपुरेषु सुनिर्वृतास्तिष्ठत निर्विशङ्काः इहागतं मां सहितं भवद्भिः वनौकसश्छिद्रमिदं विदित्वा शून्यां पुरीं दुष्प्रसहां प्रमथ्य प्रदर्शयेयुः सहसा समेताः विसर्जयित्वा सहितांस्ततस्तान् गतेषु रक्षस्सु यथा नियोगम् व्यदारयद्वानरसागरौघम् महाझषः पूर्णमिवार्णवौघम् तमापतन्तं सहसा समीक्ष्य दीप्तेषु चापं युधि राक्षसेन्द्रम् महत्समुत्पाट्य महीधराग्रम् दुद्रावरक्षोऽधिपतिं हरीशः तच्छैलशृङ्गं बहुवृक्षसानुं प्रगृह्य चिक्षेप निशाचराय तमापतन्तं सहसा समीक्ष्य बिभेद बाणैस्तपनीयपुङ्खैः तस्मिन् प्रवृद्धोत्तमसानुवृक्षे शृङ्गे विकीर्णे पतिते पृथिव्यां महाहिकल्पं शरमन्तकाभम् समादधे राक्षसलोकनाथः सतं गृहीत्वानिलतुल्यवेगम् सविस्फुलिङ्गज्वलनप्रकाशम् बाणं महेन्द्राशनितुल्यवेगम् चिक्षेप सुग्रीववधाय रुष्टः ससायको रावणबाहुमुक्तः शक्राशनिप्रख्यवपुः सिताग्रः सुग्रीवमासाद्य बिभेदवेगात् गुहेरिता क्रौञ्चमिवोग्रशक्तिः ससायकार्तो विपरीतचेताः कूजन् पृथिव्यां निपपात वीरः तं प्रेक्ष्य भूमौ पतितं विसञ्ज्ञम् नेदुः प्रहृष्टायुधि यातुधानाः ततो गवाक्षो गवयः सुदंष्ट्रः ततर्षभो ज्योतिमुखो नभश्च
शैलान् समुद्यम्य विवृद्धकायाः प्रदुद्रुवुस्तं प्रति राक्षसेन्द्रम् तेषां प्रहारान् सचकारमोघान् रक्षोऽधिपो बाणगणैः सिताग्रैः तान् वानरेन्द्रानपि बाणजालैः बिभेदजाम्बूनदचित्रपुङ्खैः ते वानरेन्द्रास्त्रिदशारिबाणैः भिन्नानि पेतुर्भुवि भीमकायाः ततस्तु तद्वानरसैन्यमुग्रम् प्रच्छादयामास स बाणजालैः ते वध्यमानाः पतिताः प्रवीराः नानद्यमाना भयशल्यविद्धाः शाखामृगा रावणसायकार्ताः जग्मुः शरण्यं शरणं स्मरामम् ततो महात्मा स धनुर्धनुष्मान् आदाय रामः सहसा जगाम तं लक्ष्मणः प्राञ्जलिरभ्युपेत्य उवाच वाक्यं परमार्थयुक्तम् काममार्य सुपर्याप्तः वधायास्य दुरात्मनः विधमिष्याम्यहं नीचम् अनुजानीहि मां प्रभो तमब्रवीन्महातेजाः रामः सत्यपराक्रमः गच्छ यत्नपरश्चापि भव लक्ष्मणसंयुगे रावणो हि महावीर्यः रणेऽद्भुतपराक्रमः त्रैलोक्येनापि संक्रुद्धः दुष्प्रसह्यो न संशयः तस्य छिद्राणि मार्गस्व स्वच्छिद्राणि च लक्षय चक्षुषा धनुषा यत्नात् रक्षात्मानं समाहितः राघवस्य वचः श्रुत्वा परिष्वज्याभिपूज्य च अभिवाद्य ततो रामं ययौ सौमित्रिराहवम् स रावणं वारणहस्तबाहुः ददर्श दीप्तोद्यतभीमचापम् प्रच्छादयन्तं शरवृष्टिजालैः तान् वानरान् भिन्नविकीर्णदेहान् तमालोक्य महातेजाः हनूमान् मारुतात्मजः निवार्य शरजालानि प्रदुद्रावस रावणम् रथं तस्य समासाद्य भुजम् उद्यम्य दक्षिणम् त्रासयन् रावणं धीमान् हनूमान् वाक्यमब्रवीत् देवदानवगन्धर्वैः यक्षैश्च सह राक्षसैः अवध्यत्वं त्वया प्राप्तं वानरेभ्यस्तु ते भयम् येष मे दक्षिणो बाहुः पञ्चशाखः समुद्यतः विधमिष्यति ते देहात् भूतात्मानं चिरोषितम् श्रुत्वा हनुमतो वाक्यम् रावणो भीमविक्रमः संरक्तनयनः क्रोधात्
इदं वचनमब्रवीत्। क्षिप्रं प्रहर निःशङ्कं स्थिरां कीर्तिम् अवाप्नुहि ततस्त्वां ज्ञातविक्रान्तं नाशयिष्यामि वानर। रावणस्य वच श्रुत्वा वायुसूनुर्वचोऽब्रवीत् प्रहृतं हि मया पूर्वम् अक्षं स्मर सुतं तव। एवमुक्तो महातेजाः रावणो राक्षसेश्वरः आजघानानिलसुतं तलेनोरसि वीर्यवान्। सतलाभिहतस्तेन चचाल च मुहुर्मुहुः स्थित्वा मुहूर्तं तेजस्वी स्थैर्यं कृत्वा महामतिः आजघानाभिसंक्रुद्धः तलेनैवामरद्विषम्। ततस्तलेनाभिहतः वानरेण महात्मना दशग्रीवः समाधूतः यथा भूमिचलेचलः। सङ्ग्रामे तं तथा दृष्ट्वा रावणं तलताडितं ऋषयो वानराः सिद्धाः नेदुर्देवाः सहासुरैः। अथाश्वास्य महातेजाः रावणो वाक्यमब्रवीत् साधु वानरवीर्येण श्लाघनीयोऽसि मे रिपुः। रावणेनैव मुक्तस्तु मारुतिर्वाक्यमब्रवीत् धिगस्तु मम वीर्येण यस्त्वं जीवसि रावण। सकृत्तु प्रहरेदानीं दुर्बुद्धे किं विकथसे ततस्त्वां मामिका मुष्टिः नयिष्यति यमक्षयम्। ततो मारुतिवाक्येन क्रोधस्तस्य तदाज्वलत् संरक्तनयनो यत्नान्मुष्टिम् उद्यम्य दक्षिणम् पातयामास वेगेन वानरोरसि वीर्यवान्। हनूमान् वक्षसि व्यूढे सञ्चचाल हतः पुनः विह्वलन्तु तदा दृष्ट्वा हनूमन्तं महाबलं रथेनातिरथः शीघ्रं नीलं प्रति समभ्यगात्। राक्षसानाम् अधिपतिः दशग्रीवः प्रतापवान् पन्नगप्रतिमैर्भीमैः परमर्मातिभेदिभिः शरैरादीपयामास नीलं हरिचमूपतिम्। सशरौघसमायस्तः नीलः कपिचमूपतिः करेणैकेन शैलाग्रं रक्षोऽधिपतये सृजत्। हनुमानपि तेजस्वी समाश्वस्तो महामनाः विप्रेक्षमाणो युद्धेप्सुः सरोषम् इदमब्रवीत्। नीलेन सह संयुक्तम् रावणं राक्षसेश्वरम् अन्येन युध्यमानस्य न युक्तम् अभिधावनम्। रावणोऽपि महातेजाः तच्छृङ्गं सप्तभिः शरैः आजघानसुतीक्ष्णाग्रैः
तद्विकीर्णं पपातः तद्विकीर्णं गिरेः शृङ्गं दृष्ट्वा हरिचमूपतिः कालाग्निरिव जज्वाल क्रोधेन परवीरः सोऽश्वकर्णान् धवान् सालान् चूतांश्चापि सुपुष्पितान् अन्यांश्च विविधान् वृक्षान् नीलश्चिक्षेप संयुगे स तान् वृक्षान् समासाद्य प्रतिचिच्छेद रावणः अभ्यवर्षत् सुघोरेण शरवर्षेण पावकीम् अभिवृष्टः शरौघेण मेघेनेव महाचलः ह्रस्वं कृत्वा तदा रूपं ध्वजाग्रे निपपातः पावकात्मजमालोक्य ध्वजाग्रे समुपस्थितं जज्वाल रावणः क्रोधात् ततो नीलो ननाद च ध्वजाग्रे धनुषश्चाग्रे किरीटाग्रे च तं हरिं लक्ष्मणोऽथ हनूमांश्च दृष्ट्वा रामश्च विस्मिताः रावणोऽपि महातेजाः कपिलाघव विस्मितः अस्त्रम् आहारयामास दीप्तमाग्नेयमद्भुतम् ततस्ते चुक्रुशुर्हृष्टाः लब्धलक्षाः प्लवङ्गमाः नीललाघवसम्भ्रान्तं दृष्ट्वा रावणमाहवे वानराणाञ्च नादेन संरब्धो रावणस्तदा सम्भ्रमाविष्टहृदयः न किञ्चित् प्रत्यपद्यत आग्नेयेनाथ संयुक्तं गृहीत्वा रावणः शरं ध्वजशीर्षस्थितं नीलम् उदैक्षत निशाचरः ततोऽब्रवीन्महातेजाः रावणो राक्षसेश्वरः कपेलाघवयुक्तोऽसि मायया परयानया जीवितं खलु रक्षस्व यदि शक्नोषि वानर तानि तान्यात्मरूपाणि सृजसि त्वमनेकशः तथापि त्वां मया युक्तः सायकोऽस्त्रप्रयोजितः जीवितं परिरक्षन्तं जीवितात् भ्रंशयिष्यति एवमुक्त्वा महाबाहुः रावणो राक्षसेश्वरः सन्धाय बाणम् अस्त्रेण चमूपतिमताडयत् सोऽस्त्रयुक्तेन बाणेन नीलो वक्षसि ताडितः निर्दह्यमानः सहसा निपपातमहीतले पितृमाहात्म्यसंयोगात् आत्मनश्चापि तेजसा जानुभ्याम् अपतद्भूमौ न च प्राणैर्व्ययुज्यत विसङ्गं वानरं दृष्ट्वा दशग्रीवो रणोत्सुकः रथेनाम्बुदनादेन सौमित्रिम् अभिदुद्रुवे आसाद्य रणमध्ये तु वारयित्वा स्थितो ज्वलन् धनुर्विस्फारयामास
कम्पयन्निव मेदिनीम् तमाह सौमित्रिरदीनसत्त्वः विस्फारयन्तं धनुरप्रमेयम् अभ्येहि मामेव निशाचरेन्द्र न वानरांस्त्वं प्रतियोद्धुमर्हः स तस्य वाक्यं प्रतिपूर्णघोषम् ज्याशब्दमुग्रं च निशम्य राजा आसाद्य सौमित्रिमवस्थितं तं कोपान्वितो वाक्यमुवाच रक्षः दिष्ट्यासि मे राघव दृष्टिमार्गम् प्राप्तोऽन्तगामी विपरीतबुद्धिः अस्मिन् क्षणे यास्यसि मृत्युदेशम् संसाद्यमानो मम बाणजालैः तमाह सौमित्रिरविस्मयानः गर्जन्तमुद्वृत्तसिताग्रदंष्ट्रम् राजन्न गर्जन्ति महाप्रभावाः विकथसे पापकृतां वरिष्ठा जानामि वीर्यं तव राक्षसेन्द्र बलं प्रतापं च पराक्रमं च अवस्थितोऽहं शरचापपाणिः आगच्छ किं मोघविकथनेन स एव मुक्तः कुपितः ससर्ज रक्षोऽधिपः सप्तशरान् सुपुङ्खान् तान् लक्ष्मणः काञ्चनचित्रपुङ्खैः चिच्छेदबाणैर्निशिताग्रधारैः तान् प्रेक्षमाणः सहसा निकृत्तभोगानिव पन्नगेन्द्रान् लङ्केश्वरः क्रोधवशं जगाम ससर्ज चान्यान्निशितान् पृषत्कान् स बाणवर्षं तु ववर्ष तीव्रम् रामानुजः कार्मुकसंप्रयुक्तम् क्षुरार्धचन्द्रोत्तमकर्णिभल्लैः शरांश्च चिच्छेद न चुक्षुभे च स बाणजालान्यथ तानि मोघानि पश्यंस्त्रिदशानि राजः विसिष्मिये लक्ष्मणलाघवेन पुनश्च बाणान्निशितान्मुमोच स लक्ष्मणश्चाशुशरान् सिताग्रान् महेन्द्रवज्राशनितुल्यवेगान् सन्धाय चापे ज्वलनप्रकाशान् ससर्ज रक्षोऽधिपतेर्वधाय स तान् प्रचिच्छेदहि राक्षसेन्द्रः छित्त्वा च तान् लक्ष्मणमाजघान शरेण कालाग्निसमप्रभेण स्वयंभुदत्तेन ललाटदेशे स लक्ष्मणो रावणसायकार्तः चचालचापं शिथिलं प्रगृह्य पुनश्च संज्ञां प्रतिलभ्य कृच्छ्रात् चिच्छेदचापं त्रिदशेन्द्रशत्रोः निकृत्तचापं त्रिभिराजघान बाणैस्तदा दाशरथिः सिताग्रैः ससायकार्तो विचचाल राजा
कृच्छ्राच्च संज्ञां पुनराससाद सकृत्तचापः शरताडितश्च मेदार्द्रगात्रो रुधिरावसिक्तः जग्राहशक्तिं समुदग्रशक्तिः स्वयंभुदत्तां युधि देवशत्रुः सतां विधूमानलसन्निकाशां वित्रासिनीं वानरवाहिनीनां चिक्षेपशक्तिं तरसा ज्वलन्तीं सौमित्रये राक्षसराष्ट्रनाथः तामापतन्ती भरतानुजोग्रैः जघानबाणैश्च हुताग्निकल्पैः तथापि सा तस्य विवेशशक्तिः बाह्वन्तरं दाशरथेर्विशालम् स शक्तिमान् शक्तिसमाहतः सन् मुहुः प्रजज्वालरघुप्रवीरः तं विह्वलन्तं सहसाभ्युपेत्य जग्राह राजा तरसा भुजाभ्याम् हिमवान्मन्दरो मेरुः त्रैलोक्यं वासहामरैः शक्यं भुजाभ्याम् उद्धर्तुं न संख्ये भरतानुजः शक्त्या ब्राह्म्या हि सौमित्रिः ताडितस्तु स्तनान्तरे विष्णोरचिन्त्यं स्वं भागम् आत्मानं प्रत्यनुस्मरत् ततो दानवदर्पघ्नं सौमित्रिं देवकण्टकः तं पीडयित्वा बाहुभ्याम् अप्रभुर्लङ्घने भवत् अथैवं वैष्णवं भागं मानुषं देहमास्थितम् अथ वायुसुतः क्रुद्धः रावणं समभिद्रवत् आजघानोरसि क्रुद्धः वज्रकल्पेन मुष्टिना तेन मुष्टिप्रहारेण रावणो राक्षसेश्वरः जानुभ्याम् अपतद्भूमौ चचाल च पपात च आस्यैः सनेत्रश्रवणैः ववामरुधिरं बहु विघूर्णमानो निश्चेष्टः रथोपस्थ उपाविशत् विसंज्ञो मूर्छितश्चासीत् न च स्थानं समालभत विसंज्ञं रावणं दृष्ट्वा समरे भीमविक्रमं ऋषयो वानराः सर्वे नेदुर्देवाः सवासवाः हनूमानपि तेजस्वी लक्ष्मणं रावणार्दितम् अनयद्राघवाभ्याशं बाहुभ्यां परिगृह्यतम् वायुसूनोः सुहृत्वेन भक्त्या परमया च सह शत्रूणाम् अप्रकम्प्योऽपि लघुत्वम् अगमत्कपेः तं समुत्सृज्य सा शक्तिः सौमित्रिं युधि दुर्जयम् रावणस्य रथे तस्मिन् स्थानं पुनरुपागता आश्वस्तश्च विशल्यश्च
लक्ष्मणः शत्रुसूदनः विष्णोर्भागम् अमीमांस्यम् आत्मानं प्रत्यनुस्मरन् रावणोऽपि महातेजाः प्राप्य संज्ञां महाहवे आददे निशितान् बाणान् जग्राह च महद्धनुः निपातितमहावीरां द्रवन्तीं वानरीं च मूं राघवस्तु रणे दृष्ट्वा रावणं समभिद्रवत् अथैनम् उपसङ्गम्य हनूमान् वाक्यमब्रवीत् मम पृष्ठं समारुह्य राक्षसं शास्तुमर्हसि विष्णुर्यथा गरुत्मन्तं बलवन्तं समाहितः तच्छ्रुत्वा राघवो वाक्यं वायुपुत्रेण भाषितम् आरुरोह महाशूरः बलवन्तं महाकपिम् रथस्थं रावणं सङ्ख्ये ददर्श मनुजाधिपः तमालोक्य महातेजाः प्रदुद्रावस राघवः वैरोचनमिव क्रुद्धः विष्णुरभ्युद्यतायुधः ज्याशब्दम् अकरोत् तीव्रं वज्रनिष्पेषनिस्वनम् गिरा गम्भीरया रामः राक्षसेन्द्रम् उवाचः तिष्ठ तिष्ठ मम त्वं हि कृत्वा विप्रियमीदृशम् क्वनु राक्षसशार्दूल गतो मोक्षम् अवाप्स्यसि यदीन्द्रवैवस्वतभास्करान् वा स्वयम्भुवैश्वानरशङ्करान् वा गमिष्यसि त्वं दश वा दिशोऽथवा तथापि मे नाद्य गतो विमोक्ष्यसे यश्चैव शक्त्याभिहतस्त्वयाद्य इच्छन् विषादं सहसाभ्युपेतः स एव रक्षो गणराजमृत्युः सपुत्रदारस्य तवाद्य युद्धे एतेन चात्यद्भुतदर्शनानि शरैर्जनस्थानकृतालयानि चतुर्दशान्यात्तवरायुधानि रक्षःसहस्राणि निषूदितानि राघवस्य वच श्रुत्वा राक्षसेन्द्रो महाकपिम् वायुपुत्रं महावीर्यं वहन्तं राघवं रणे आजघान शरैस्तीक्ष्णैः कालानलशिखोपमैः राक्षसेनाहवे तस्य ताडितस्यापि सायकैः स्वभावतेजोयुक्तस्य भूयस्तेजोऽभ्यवर्धत ततो रामो महातेजाः रावणेन कृतौ रणम् दृष्ट्वा प्लवगशार्दूलम् कोपस्य वशमेयिवान् तस्याभिचङ्क्रम्य रथं सचक्रम् साश्वध्वजच्छत्रमहापताकम् ससारथिं साशनिशूलखड्गम्
रामः प्रचिच्छेदशरैः सुपुङ्खैः अथेन्द्रशत्रुं तरसा जघान बाणेन वज्राशनिसन्निभेन भुजान्तरे व्यूढसुजातरूपे वज्रेण मेरुं भगवानिवेन्द्रः यो वज्रपाताशनिसन्निपातात् न चुक्षुभेनापि चचाल राजा स रामबाणाभिहतो भृशार्तः चचाल चापञ्च मुमोच वीरः तं विह्वलन्तं प्रसमीक्ष्य रामः समाददे दीप्तमधार्धचन्द्रम् तेनार्कवर्णं सहसा किरीटम् चिच्छेदरक्षोऽधिपतेर्महात्मा तं निर्विशासीविषसन्निकाशम् शान्तार्चिषं सूर्यमिवाप्रकाशम् गतश्रियं कृत्तकिरीटकूटम् उवाच रामो युधि राक्षसेन्द्रम् कृतं त्वया कर्म महत् सुभीमम् हतप्रवीरश्च कृतस्त्वयाहम् तस्मात् परिश्रान्त इति व्यवस्य न त्वां शरैः मृत्युवशं नयामि गच्छानुजानामि रणार्दितस्त्वं प्रविश्य रात्रिञ्चर राजा लङ्काम् आश्वास्य निर्याहि रथी च धन्वी तदा बलं द्रक्ष्यसि मे रथस्थः स एव मुक्तो हतदर्पहर्षः निकृत्तचापश्च हताश्वसूतः शरार्दितः कृत्तमहाकिरीटः विवेश लङ्कां सहसा स राजा तस्मिन् प्रविष्टे रजनीचरेन्द्रे महाबले दानवदेवशत्रौ हरीन् विशल्यान् सह लक्ष्मणेन चकार रामः परमाहवाग्रे तस्मिन् प्रभिन्ने त्रिदशेन्द्रशत्रौ सुरासुरा भूतगणादिशश्च ससागराः सर्षिमहोरगाश्च तथैव भूम्यम्बुचराश्च हृष्टाः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 59तमः सर्गः।